सर्वशत्रुभयङ्करी भक्तिभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाचूटसमायुक्ते लोलाजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रुं ह्रुं कामये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरेद्देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वन्द्वन्वन्दिते करुणामयी तारे ताराधिनाथस्य त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दशां नवम्यां यः पठेन्नरः षण्मासैः सिद्धिमाप्नोति नात्र कार्या विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि संग्रामे जाड्ये दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति नीलसरस्वती स्तोत्रं सम्पूर्णम्।